कान्ताय कल्याणनिधये निधयेऽर्तिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकसुभुविभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्गये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयव सौन्दर्य सम्पदा सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद् वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशेषिने सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् प्रसवे अश्विनो बाहुभ्यां पूष्णहस्ताभ्यां प्रतिगृह्णामि देवस्य त्वा सवितप्रसवे अश्विनो बाहुभ्यां पूष्णहस्ताभ्यां प्रतिगृह्णामि हवमानसवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्त विश्व आयवः जातवेद पवित्रवते पवित्रेण शुभनायिमा शुक्रेण देवदीज्यते अग्ने कृत्वा कृतो गुम्रनो एते पवित्रमर्चिषि अग्ने विततवन्तरा ब्रह्मदेन पुनीमहे भाभ्या देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनदे देव्यागाते यस्यैव पेसनो वेदवृष्टाः तयामदन्त सदमाद्येषु वयगस्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मापनादो वाद प्राणेने शिरोमयो भूः द्यावा पृथिवी पैसापयोभिः कृतावरी यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः वर्धिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो